Namaste, dear friends and readers. Happy Chaitra Navaratri. Today is the 5th day of Chaitra Navaratri. We will be reciting the Chaturvedakrita Bhagavati Stuti from Mahabhagavata Upapurana. This is given in the first chapter of Mahabhagavata Upapurana. Let us chant now. ऋग्वेद उवाच यदन्तस्थानि भूतानि यतः सर्वं प्रवर्तते यदाह तत्परं तत्त्वं साक्षात् भगवती स्वयं। यजुर्वेद उवाच या यज्ञैरखिलैः सर्वैर् ईश्वरेण समिज्यते यतः प्रमाणं हि वयं सैका भगवती स्वयं। सामवेद उवाच येदं धार्यते विश्वं योगिभिर्या विचिन्त्यते येदं भासते विश्वं सैका दुर्गा जगन्मयी। अथर्ववेद उवाच यां प्रपश्यन्ति देवेशीं भक्त्यानुग्रहिणो जनाः तमाहुः परमं ब्रह्म दुर्गां भगवतीं पुमान्। सूत उवाच श्रुतिरितं निशम्येत्थं व्यासः सत्यवती सुतः दुर्गां भगवतीं मेने परं ब्रह्मेति निश्चितम्। श्रुतयस्त्वेवमुक्त्वा ताः पुनरूचुर्महामुनिं प्रत्यक्षं दर्शयिष्यामो यथास्माभिरुदाहृतम्। इत्येवमुक्त्वा श्रुतयः तुष्टुवुः परमेश्वरीं सर्वदेवमयीं शुद्धां सच्चिदानन्दविग्रहाम्। श्रुतय ऊचुः दुर्गे विश्वमयि प्रसीद परमे सृष्ट्यादिकार्यत्रये ब्रह्माद्याः पुरुषास्त्रयो निजगुणैः त्वत्स्वेच्छया कल्पिताः नो ते कोऽपि च कल्पकोऽत्र भुवने विद्येत मातर्यतः। कः शक्तः परिवर्णितुं तव गुणाल्लोके भवेद्दुर्गमान्। त्वामाराध्य हरिर्निहत्य समरे दैत्यान् रणे दुर्जयान् त्रैलोक्यं परिपाति शम्भुरपि ते धृत्वा पदं वक्षसि। त्रैलोक्य क्षयकारकं समपिबध् यत्कालकूटं विषं किं ते वाचरितं वयं त्रिजगतां ब्रूमः परित्र्यम्बिके। या पुंसः परमस्य देहिन इह स्वीयैर्गुणैर्मायया देहाख्यापि चिदात्मिकापि च परिस्पन्दादिशक्तिः परा त्वन्माया परिमोहितास्तनुभृतो यामेव देहस्थितां भेदज्ञानवशाद्वदन्ति पुरुषं तस्मै नमस्तेऽम्बिके। स्त्रीपुंस्त्वप्रमुखैरुपाधिनिचयैर्हीनं परं ब्रह्म यत् त्वत्तो या प्रथमं बभूव जगतां सृष्टौ सिसृक्षा स्वयं। या शक्तिः परमापि यच्च समभून्मूर्तिद्वयं शक्तितः त्वन्मायामयमेव तेन हि परं ब्रह्मापि शक्त्यात्मकम्। तोयोत्थं करकादिकं जलमयं दृष्ट्वा यथा निश्चयः तोयत्वेन भवेद्ग्रहोऽप्यभिमताम् तथ्यं तथैव ध्रुवम् ब्रह्मोत्थानमनन्तरं
इत्थं सकलं विलोक्य मनसा शक्त्यात्मकं ब्रह्म तत् शक्तित्वेन विनिश्चितः पुरुषधीः पारम्परा ब्रह्मणि षट्चक्रेषु लसन्ति ते तनुमतां ब्रह्मादयः षट्शिवाः ते प्रेता भवदाश्रयाच्च परमेशत्वं समायान्ति हि तस्मादीश्वरता शिवे न हि शिवे त्वय्येव विश्वाम्बिके त्वं देवि त्रिदशैकवन्दितपदे दुर्गे प्रसीदस्व नः। सूत उवाच इत्येवं श्रुतिवाक्यैस्तु श्रुतिभिः संस्तुता सती स्वरूपं दर्शयामास जगदम्बा सनातनी ज्योतिरूपा हि सा देवी सर्वप्राणिव्यवस्थिता व्यासस्य संशयं छेत्तुं स्वतन्त्राकृतिमादधे स्फुरत्सूर्यसहस्राभां चन्द्रकोटिसमद्युतिं सहस्रबाहुभिर्युक्तां दिव्यास्त्रैरभिसंवृतां दिव्यालङ्कारभूषाढ्यां दिव्यगन्धानुलेपनां सिंहपृष्ठे समारूढां कदाचित् शववाहनां चतुर्भिर्बाहुभिर्युक्ता नवीनजलदप्रभा द्विभुजा च चतुर्हस्ता तथा दशभुजाक्षणे अष्टादशभुजा क्वापि शतसंख्यभुजा तथा अनन्तबाहुभिर्युक्ता दिव्यरूपधराक्षणे कदाचिद् विष्णुरूपा च वामे च कमलालया राधया सहिता कस्मात् कदाचित् कृष्णरूपिणी वामाङ्गादिगता वाणी कदाचित् ब्रह्मरूपिणी कदाचित् शिवरूपा च गौरी वामाङ्गसंस्थिता एवं सर्वमयी देवी कृत्वा रूपाण्यनेकधा व्यासस्य संशयच्छेदं चकार ब्रह्मरूपिणी। सूत उवाच एवं रूपाणि चालोक्य पराशरसुतो मुनिः तां ज्ञात्वा परमं ब्रह्म जीवन्मुक्तो बभूवः।